लिनक्स सञ्चिकायाः धर्माः इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। एक्जाम्पल1 एक्जाम्पल2 एक्जाम्पल3 एक्जाम्पल4 एक्जाम्पल5 टेस्टचाउन च इति आसां रिक्तसञ्चिकानां निर्माणम् इति अस्य पाठस्य पूर्व आवश्यकता। कृपया test_chown तथैव डायरेक्ट्री1 इति सन्धारिकाद्वयं रिक्तं निर्मातु। सञ्चिकाधर्मः नाम किञ्चन मेटाडेटा यत् सङ्गणकसञ्चिकां वर्णयति तत् सम्बद्धं वा भवति इति। सञ्चिकाधर्माः नाम केचन विशेषाः ये सञ्चिकां वर्णयन्ति, यथा तत् स्वामिनं, तत् प्रकारं, तत् उपयोगस्य अनुमतिं च। सञ्चिकायाः सन्धारिकायाः वा स्वामित्वं परिवर्तयितुं chown इति आदेशः प्रयुज्यते। एषः व्यवस्थापकः आदेशः अस्ति। मूल उपयोक्ता एव सञ्चिकायाः सन्धारिकायाः वा स्वामित्वं परिवर्तयितुं शक्नोति। chown आदेशस्य अन्वयः अस्ति chown स्पेस् ऑप्शन्स् स्पेस् स्वामिनाम स्पेस् सञ्चिकानाम सन्धारिकानाम वा। वयं chown आदेशेन सह एतान् पर्यायान् अपि दातुं शक्नुमः। -r इत्यनेन सन्धारिकायाः उपसन्धारिकायां विद्यमानानां सञ्चिकानाम् अनुमतिः परिवर्त्यते यस्यां भवान् साम्प्रतम् अस्ति। -c इत्यनेन प्रत्येकं सञ्चिकायाः अनुमतिः परिवर्त्यते। -f इत्यनेन chown आदेशे दोषदर्शनं निवार्यते। अधुना वयं कानिचन प्रत्यक्षं पश्यामः। अथ टर्मिनल प्रति गच्छतु। वयं सन्धारिकां गच्छामः यत्र अस्माभिः रिक्तसञ्चिकाः धारिकाः च निर्मिताः सन्ति। तन्निमित्तं cd स्पेस् desktop/file attribute enter नुदतु। अधुना आदेशं टङ्कयतु ls स्पेस् -l स्पेस् testchown enter नुदतु। अत्र वयं पश्यामः टेस्टचाउन इत्यस्याः सञ्चिकायाः स्वामी शाहिदः अस्ति। सञ्चिकायाः स्वामिनं परिवर्तयितुं टङ्कयतु सुदो स्पेस् c -hown स्पेस् anusha स्पेस् टेस्टचाउन नाम testchown enter नुदतु। सुदो कूटशब्दं लिखतु पुनः enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l स्पेस् testchown enter नुदतु। अत्र वयं पश्यामः सञ्चिकायाः नूतना स्वामिनी अनुषा अस्ति इति। अधुना वयं द्रक्ष्यामः सन्धारिकायाः स्वामित्वं कथं परिवर्तनीयम् इति। टङ्कयतु ls -l enter नुदतु। अत्र वयं द्रष्टुं शक्नुमः test_chown सन्धारिकायाः स्वामी शाहिदः अस्ति। सन्धारिकायाः स्वामित्वं परिवर्तयितुम् आदेशं टङ्कयतु सुदो स्पेस् chown स्पेस् -R स्पेस् anusha स्पेस् test_chown यत् अस्ति सन्धारिका नाम। enter आवश्यकः चेत् सुदो कूटशब्दं लिखतु पुनः enter नुदतु। अस्माकं स्पष्टतार्थं Ctrl L नुत्वा पटलं स्वच्छं कुर्मः। अधुना टङ्कयतु ls स्पेस् -l enter। अत्र वयं पश्यामः सन्धारिकायाः नूतना स्वामिनी अस्ति अनुषा। chmod इति आदेशः सञ्चिकानाम् उपयोगस्य अनुमतिं परिवर्तयितुं प्रयुज्यते। chmod इति आदेशस्य अन्वयः अस्ति chmod स्पेस् पर्यायः स्पेस् मोड स्पेस् सञ्चिकानाम। वयं chmod इति आदेशेन सह एतान् पर्यायान् अपि दातुं शक्नुमः। -c परिवर्तितसञ्चिकानां मुद्रणविषयकं ज्ञानं दातुं, तथैव -f chmod याः सञ्चिकाः परिवर्तयितुं न शक्नोति तासां ज्ञानम् उपयोक्तुः न भवेत् इति अतः प्रयुज्यते। अनुमतेः एते प्रकाराः सन्ति r पठनं, w लेखनं, x सञ्चालनं, s उपयोक्तुः वर्गस्य वा id विन्यसनम्। अथवा वयं अङ्कत्रयस्य अष्टकेन अनुमतिः निर्देष्टुं शक्नुमः।
प्रथमः अङ्कः स्वामिनः अनुमतेः कृते भवति, द्वितीयः समूहस्य अनुमतेः कृते भवति, तृतीयः च अन्यस्य अनुमतेः कृते भवति। एतानि अष्टकमूल्यानि योजयित्वा अनुमतयः गणिताः भवन्ति। 4 इत्युक्ते पठनं, 2 इत्युक्ते लेखनं, 1 इत्युक्ते अनुष्ठानम्। अधुना वयं चमोड इत्यस्य कानिचन उदाहरणानि पश्यामः। टर्मिनल प्रति गच्छतु। एक्जिक्यूट बाय यूजर इति अनुमतिं एक्जाम्पल1 इति सञ्चिकया योजयितुम् आदेशं लिखतु। तस्मात् पूर्वम् अहं पुनः Ctrl L नुत्वा पटलं स्वच्छं करोमि। टङ्कयामः चमोड स्पेस् u+x स्पेस् एक्जाम्पल1। Enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल1। परिवर्तनं द्रष्टुं Enter नुदतु। अत्र स्वामिनः read/write/execute इति अनुमतिः, ग्रुपतः read/execute इति अनुमतिः, अन्यतः च execute only इति अनुमतिः एक्जाम्पल1 इति सञ्चिकायाः कृते नियोक्तुं शक्या। अधुना संसूचके टङ्कयतु चमोड स्पेस् 751 स्पेस् एक्जाम्पल1। Enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल1। Enter नुदतु। अत्र वयं पश्यामः यत् उपरितन आदेशः स्वामिनः read/write/execute इति अनुमत्या, ग्रुपतः read/execute इति अनुमत्या, अन्यतः execute only इति अनुमत्या च एक्जाम्पल1 सञ्चिकायाः कृते नियुक्तः। प्रत्येकस्य कृते read only इति अनुमतिं एक्जाम्पल1 सञ्चिकया नियोक्तुम् आदेशं टङ्कयतु chmod स्पेस् r स्पेस् एक्जाम्पल1। Enter नुदतु। अधुना आदेशं टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल1। Enter नुदतु। अत्र वयं पश्यामः यत् प्रत्येकस्य कृते एक्जाम्पल1 इति अनया सञ्चिकया read only इति अनुमतिः नियुक्ता। पुनः पुनः अनुमतिं परिवर्तयितुम् अपि च प्रत्येकस्य कृते read and execute निर्देष्टुं, तथा च डायरेक्ट्री1 इत्यस्याः स्वामिनं राइट एक्सेस् दातुम् आदेशं टङ्कयतु chmod स्पेस् -R स्पेस् 755 स्पेस् डायरेक्ट्री1। Enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l। परिवर्तनं द्रष्टुं Enter नुदतु। एक्जाम्पल2 इति सञ्चिकायाः कृते यूजर एक्जिक्यूट अनुमतिं दातुम् आदेशं टङ्कयतु chmod स्पेस् u+x स्पेस् एक्जाम्पल2। Enter नुदतु। अधुना आदेशं टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल2। Enter नुदतु। अत्र वयं द्रष्टुं शक्नुमः एक्जिक्यूट इति अनुमतिः एक्जाम्पल2 निमित्तम् उपयोक्तुः कृते नियुक्ता। एक्जाम्पल3 निमित्तं ग्रुप मध्ये राइट इति अनुमतिं योजयितुम् आदेशं टङ्कयतु chmod स्पेस् g+w स्पेस् एक्जाम्पल3। Enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल3। Enter नुदतु। अत्र वयं पश्यामः यत् ग्रुप मध्ये राइट इति अनुमतिः समाविष्टा। सर्वतः राइट इति अनुमतिं निष्कासयितुम् आदेशं टङ्कयतु chmod स्पेस् a-w स्पेस् एक्जाम्पल3। Enter नुदतु। अधुना टङ्कयतु ls स्पेस् -l स्पेस् एक्जाम्पल3। Enter।
अत्र वयं पश्यामः यत् राइट इति अनुमतिः सर्वतः निष्कासिता। chgrp इति आदेशः सञ्चिकानां वर्गं परिवर्तयितुं प्रयुज्यते। न्यू ग्रुप इति एकः ग्रुप इद् क्रमाङ्कः अथवा /etc/group मध्ये स्थितं ग्रुप नाम भवति। केवलं सञ्चिकायाः स्वामी अथवा अधिकृत उपयोक्ता ग्रुप परिवर्तयितुं शक्नोति। chgrp इत्यादेशस्य कृते अन्वयः अस्ति chgrp स्पेस् पर्यायः स्पेस् न्यू ग्रुप स्पेस् फाइल्स्। टर्मिनल प्रति गच्छामः। अधुना वयं chgrp आदेशस्य उदाहरणानि पश्यामः। आदेशं टङ्कयतु ls स्पेस् -l स्पेस् example4 Enter नुदतु। अत्र वयं पश्यामः यत् शाहिद उपयोक्तुः कृते ग्रुप अनुमतिः अस्ति। ग्रुप अनुमतिं परिवर्तयितुम् आदेशं टङ्कयतु sudo स्पेस् chgrp स्पेस् रोहित स्पेस् example4 Enter नुदतु। आवश्यकः चेत् सुदो कूटशब्दं ददातु। अधुना आदेशं टङ्कयतु ls स्पेस् -l स्पेस् example4 Enter नुदतु। वयमत्र पश्यामः यत् शाहिद इत्यस्य स्थाने रोहित इति परिवर्तितं ग्रुप दृश्यते। इनोड क्रमाङ्कः इत्येषः अनन्यपूर्णाङ्कः डिवाइस इत्यनेन नियुक्तः भवति। इनोड नियतसञ्चिकायाः विषये सन्धारिकायाः विषये वा प्राथमिकं ज्ञानं संगृह्णाति। सर्वाः सञ्चिकाः इनोड्स इत्येभिः सह हार्ड लिंक्स द्वारा अन्विताः भवन्ति। यदा कदापि किञ्चन प्रोग्राम सञ्चिकां नाम्ना निर्दिशति तदा सिस्टम् वस्तुतः अनुरूपं इनोड अन्वेष्टुं सञ्चिकानाम्नः उपयोगं करोति। वयं सञ्चिकायाः इनोड क्रमाङ्कं द्रष्टुं ls स्पेस् -i इति आदेशम् उपयोक्तुं शक्नुमः। आदेशं टङ्कयतु ls स्पेस् -i स्पेस् example5 Enter नुदतु। सञ्चिकायाः पूर्वं लिखितः क्रमाङ्कः सञ्चिकायाः इनोड क्रमाङ्कः भवति। इनोड एकस्मिन् समये निश्चितरूपेण एकया एव सन्धारिकया सम्बद्धं भवति। हार्ड लिंक्स एकस्य इनोड द्वारा अनेकैः सन्धारिकानामभिः सह सम्बद्धानि भवन्ति। लिंक निर्मातुं ln इति आदेशः अस्ति। हार्ड लिंक निर्मातुं ln इति आदेशस्य कृते अन्वयः अस्ति ln स्पेस् सोर्स स्पेस् लिंक। अस्मिन् सोर्स इति विद्यमाना सञ्चिका अस्ति। लिंक इति सञ्चिका च निर्मातव्या अस्ति। अधुना वयं हार्ड लिंक इत्यस्य कतिचन उदाहरणानि पश्यामः। अहं पुनः पटलं स्वच्छं करोमि। अधुना टङ्कयतु ln स्पेस् example1 स्पेस् example ln Enter नुदतु। सञ्चिकाद्वयस्य अपि इनोड क्रमाङ्कं दर्शयितुं टङ्कयतु ls स्पेस् -i स्पेस् example1 स्पेस् example ln Enter नुदतु। अत्र वयं पश्यामः यत् सञ्चिकाद्वयस्य अपि इनोड क्रमाङ्कः समानः अस्ति। example1 इत्यस्याः सञ्चिकायाः कृते फाइल example ln इति हार्ड लिंक अस्ति। सॉफ्ट लिंक सिम्बॉलिक लिंक इति सञ्चिकायाः कश्चन विशिष्टः प्रकारः यः सन्धारिकायाः अन्यसञ्चिकायाः वा सन्दर्भं सम्पूर्णमार्गनाम्ना सम्बद्धमार्गनाम्ना वा समाविशति। सॉफ्ट लिंक निर्मातुं ln आदेशस्य अन्वयः अस्ति ln स्पेस् -s स्पेस् टार्गेट सञ्चिकानाम स्पेस् सिम्बॉलिक सञ्चिकानाम। अधुना वयं सॉफ्ट लिंक इत्यस्य कतिचन उदाहरणानि पश्यामः। सॉफ्ट लिंक निर्मातुम् आदेशं टङ्कयतु ln स्पेस् -s स्पेस् example1 स्पेस् example soft Enter नुदतु। अधुना सञ्चिकाद्वयस्य अपि इनोड क्रमाङ्कं सूचीं च दर्शयितुम् आदेशं टङ्कयतु ls स्पेस् -li
स्पेस् एक्जाम्पल1 स्पेस् एक्जाम्पलसॉफ्ट Enter नुदतु। अत्र वयं पश्यामः यत् सञ्चिकाद्वयस्य इनोड क्रमाङ्कः भिन्नः अस्ति, अपि च एक्जाम्पलसॉफ्ट इति एक्जाम्पल1 इत्यस्य सॉफ्ट लिंक अस्ति। अथ पाठेऽस्मिन् अस्माभि लिनक्स सञ्चिकानां धर्माः पठिताः, यथा अनुमतेः स्वामित्वस्य वर्गस्य च परिवर्तनम्, सञ्चिकायाः इनोड सॉफ्ट हार्ड लिंक च इत्यस्य विषये अपि पठितम्। अत्र पाठः असौ समाप्यते। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः, यः नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी इत्यनेन साहाय्यीकृतः। अस्य अधिकज्ञानम् अस्मिन् सन्धाने उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं नन्दिनी IIT मुम्बईतः आपृच्छते भवन्तं। संपर्कार्थं धन्यवादाः।